वेदस्य परिचयः वेदः नाम ज्ञानराशिः इत्यर्थः विदज्ञाने इत्यर्थकाद्धातोः घञ् प्रत्यये विभक्तिकार्ये वेदशब्दः निष्पद्यते अत एव सर्वज्ञानमयो हि सः इति विद्वांसः कथयन्ति इत्युक्ते वेदः इत्यर्थः वेदाः चत्वारः सन्ति ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः आदौ तावत् त्रयः वेदाः आसन् इति विद्वांसः कथयन्ति स्त्रियाम् ऋक्सामयजुषी इति वेदास्त्रयस्त्रयी ඉති අමරකෝෂය කත්යත වේදස්ය ත්‍රයිී ඉති නාමාන්තරම් ඉ්‍යුක්තේ වදාහ තරයහ ඒවා ආසන් ඉති ඥයත ඔවන්කාරාතු තරයහ වේදාහ නිෂ්පන්නා හා තත්‍ර භගවාන් මහර්ෂිහි ව්‍යසහ ත්‍රීන්වේධාන විභක්තවාන් ඉති විද්වාම සහකත යන්ති महानारायणोपनिषदि अपि ज्ञायते अकार उकार मकार इति अकारात् ऋग्वेदः उकारात् यजुर्वेदः एवं मकारात् सामवेदः इति एवञ्च त्रयः वेदाः पूर्वम् आसन् इति एतस्य अभिप्रायः तर्हि चतुर्थः वेदः केन उक्तः इत्युक्ते भगवता महर्षिणा दृष्टः इति ज्ञायते। एवञ्च चत्वारः वेदाः अस्माकं भारतीयसंस्कृतौ विराजन्ते एवं प्रत्येकं वेदस्यापि चत्वारः भागाः वर्तन्ते संहिता ब्राह्मणम् आरण्यकम् उपनिषत् इति एवं प्रत्येकं वेदस्यापि चत्वारः भागाः सन्ति इत्यर्थः ऋग्वेदः प्रार्थनारूपः देवतानां स्तुतिरूपः छन्दोबद्धः वर्तते यजुर्वेदः गद्यात्मकः यज्ञयागादिबोधकः वर्तते सामवेदः देवतानां स्तुतिरूपः गानात्मकः वर्तते अथर्ववेदः आभिचारिककर्मणां आयुर्वेद शकुन पशु पक्ष्यादि शास्त्राणां विद्यानां बोधकः भवति एवं चतुर्णां वेदानां स्वरूपं प्रत्येकं वेदस्यापि एकैकः एक अधिकारी अस्ति ऋग्वेदस्य अधिकारी भवति होता यजुर्वेदस्य अधिकारी भवति अध्वर्युः सामवेदस्य अधिकारी भवति उद्गाता एवम् अथर्ववेदस्य अधिकारी भवति ब्रह्मा एवञ्च चत्वारः वेदाः चत्वारः अधिकारिणः महाभाष्ये भाष्यकारः पतञ्जलिः कथयति वेदस्य बह्व्यः शाखाः वर्तन्ते यथा एकशतमध्वर्युशाखाः सहस्रवर्त्मा सामवेदः एकविंशतिधा बाहुरुच्यं नवधा अथर्वणवेदः इति इत्युक्ते ऋग्वेदस्य एकविंशतिः शाखाः वर्तन्ते यजुर्वेदस्य शतं शाखाः वर्तन्ते सामवेदस्य सहस्रं शाखाः वर्तन्ते एवम् अथर्ववेदस्य नवशाखाः वर्तन्ते इति एवं, एवं महाभाष्ये दृश्यते परन्तु संप्रति बह्व्यः शाखाः विलुप्ताः अवलोक्यन्ते काश्चन एव शाखाः सम्प्रति दृश्यमानाः वर्तन्ते ऋग्वेदः यद्यपि देवतानां स्तुतिरूपः प्रार्थनारूपः तथापि अक्षैः मादीव्यः इत्युक्ते अक्षक्रीडां मा क्रीडतु इत्यर्थः एवं कृषिम् इत् कृषस्व कृषिम् अवश्यं करोतु इत्यादयः उपदेशात्मकाः मन्त्राः अपि ऋग्वेदे अवलोक्यन्ते अतः ऋग्वेदे केवलं प्रार्थनारूपाः एव मन्त्राः न अपि तु उपदेशात्मकाः मन्त्राः अपि दृश्यन्ते यजुर्वेदः द्विविधः शुक्लयजुर्वेदः कृष्णयजुर्वेदः इति कृष्णयजुर्वेदादेव तैत्तरीयोपनिषद् उद्धृता वर्तते सत्यं वद धर्मञ्चर स्वाध्यायान्मा प्रमदः इत्यादिवाक्यानि तैत्तरीयोपनिषदि दृश्यन्ते सत्यं वदतु धर्मस्य आचरणम् करोतु स्वाध्यायात् कदापि च्युतः मा भवतु इति तेषां मन्त्राणाम् अर्थः इतोपि अस्माभिः अत्यन्तं महत्वपूर्णाः मन्त्राः ज्ञातव्याः यथा सत्यं धर्मश्चैतानि मामाः शिशुः इति सत्यं धर्मः च एतानि मा मा अः इति इत्युक्ते सत्यं तथा धर्मः एतानि मां मा त्यजन्तु इति तस्य अर्थः एवं मा कस्य स्विद्धनम् इत्युक्ते अन्यदीयस्य कस्यचित् धनस्य इच्छां मा करोतु इत्यर्थः एवमेव ಶನ್ನೋ ಭವತು ಇತ್ಯುಕ್ತೆ ಅಸ್ಮಾಕಂ ಮಂಗಲಂ ್ಪದ ಶುಷ್ ಅಸ್ಲಂ ಅನುಷ್ಯಾಷ್ಯಾದೀ ಗೃಹೇ ಸ್ಥಿ ಮಾರ್ಜಾರ ಶುನಕೀನಾ ಪಶುಪಕ್ಷೀಣ सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम। इत्युक्ते भवन्तः मिलित्वा चलन्तु मिलित्वा गच्छन्तु भवन्तः मिलित्वा कथयन्तु भवन्तः अन्येषां मनांसि जानन्तु इति अस्य मन्त्रस्य अर्थः एतादृशाः बहवः मन्त्राः वेदे निहिताः वर्तन्ते यदि वेदाः सम्यक् ज्ञातव्याः तर्हि वेदाङ्गान्यपि अवश्यम् अस्माभिः पठनीयानि च तानि वेदाङ्गानि इत्युक्ते शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषं कल्पः इति तदेव उक्तम् अमरकोशे शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा कल्पश्चेतिषडङ्गानि वेदस्याहुर्मनीषिणः इति वर्णोच्चारणं यत्र शिक्ष्यते सा शिक्षा भवति वर्णानाम् उच्चारणं कथं कर्तव्यं व्यञ्जनवर्णानां वा भवतु स्वरवर्णानां वा भवतु विसर्गादीनां वा भवतु कथम् उच्चारणं कर्तव्यम् इति शिक्षायां प्रतिपादितं वर्तते द्वितीयं व्याकरणं किं नाम व्याकरणम् इत्युक्ते व्याक्रियन्ते शब्दाः अनेन इति व्याकरणं प्रकृतिप्रत्यय तदर्थपुरस्सरं शब्दाः व्याकरणेन निष्पाद्यन्ते व्युत्पाद्यन्ते इत्यर्थः तृतीयं भवति छन्दः छन्दः वर्णान् मन्त्रान् श्लोकान् वा క్రమేణ నిబద్ధనాతి నిబద్ధ్నామబద్ధేణ మంత్రా ఛందసి ఛందసిం నిరుక్తం శబ్దాం నిర్వచనం క్రియతే నిరుక్తాస్త్రేణ శబ్దాం క అర్థ కథం శబ్ద నిష్పద్య నిరుచ్యేది నిర్వచన కార్యం భవతి కార్యం భవతి ఏం జ్యోతిషం ज्योतिंषिग्रहनक्षत्राणि अधिकृत्य कृतो ग्रन्थः ज्योतिषं भवति कस्मिन् समये किं कार्यं कर्तव्यं कः यागः कर्तव्यः कः कालः योज्यः कः कालः युक्तः इति ज्ञातुं ज्योतिषस्य उपयोगः भवति वेदे यागाः यज्ञाः उक्ताः ते कस्मिन् समये करणीयाः इति ज्योतिषशास्त्रेण ज्ञातुं शक्यते एवं कल्पः श्रौतस्मार्तकर्माणि कल्पसूत्रेषु निबद्धानि वर्तन्ते कल्पशास्त्रस्य एतदेव कार्यं भवति यागाः यज्ञाः एवं पूजादयः कथं कर्तव्याः इति प्रतिपादनम् एवञ्च शिक्षा व्याकरणं छन्दः निरुक्तं ज्यौतिषं कल्पः एवं रूपेण वेदस्य षड् अङ्गानि उक्तानि तदेव पाणिनीयशिक्षायां दृश्यते छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ उच्यते ज्योतिषामयनं चक्षुः निरुक्तं श्रोत्रमुच्यते तु वेदस्य मुखम् व्याकरणम् स्मृतं तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते पादौ छन्दः भवति वेदरूपशरीरस्य हस्तौ कल्पः भवति वेदरूपशरीरस्य नेत्रं ज्योतिषं भवति वेदरूपशरीरस्य श्रोत्रं निरुक्तं भवति वेदरूपशरीरस्य घ्राणं नासिका शिक्षा भवति एवं वेदरूपशरीरस्य मुखं व्याकरणं भवति एतत् सर्वम् अधीत्यैव मनुष्यः ब्रह्मलोके पूज्यते इति अस्य श्लोकस्य अर्थः भवति एवं रूपेण ಮಹಾಭಾ ಕಥ್ಯತೆ ನಿರ್ಮೋ ವೇದೋ ಅಧ್ಯ ಜ್ಞೇಯಶ್ಚನ ಕಥೇದ ಪೇದ ಅಧ್ಯೇತೇತಃ ಇಶ್ನಾನ್ ಅಪೃಷ್ಟೇ ವೇದ ಬ್ರಹ್ಮಣ್ಯ ಅನ್ಯಷ್ಟು